देवी त्वं भक्तिदुर्लभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यतनतः देव्योवाच शृणुदेवी प्रवक्ष्यामि कलौ सर्वेश साधनं मया तवैव स्नेहानाप्यम्बा स्तुतिः प्रकाश्यते ॐ अस्य श्रीदुर्गा सप्तश्लोकी श्रोतमन्त्रस्य नारायण ऋषिः अनुष्टुप् श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः दुर्गा प्रीत्यर्थ सप्तश्लोकी दुर्गा पाठे विनियोगः ॐ ज्ञाननामापि चेतांसि देवी भगवती सा बालादाकेशमोहाय महामाया प्रयज्यते दुर्गे स्मिता हर्षि भीतिमशेखजन्तोः स्वास्थैः स्मिता मतिमतीवं शुभान् ददासि दारिद्र्यदुःखभयहरणिका त्वदन्या सर्वोपकारकरणाय सदा रद्रचित्ताः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागतदीनार्थपरित्राणपारायणे सर्वशातिर्हरे देवी नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभयस्त्राहिनो देवी दुर्गा देवी नमोऽस्तुते रोगान् शेखापञ्चितोष्टां रुष्टातु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वमस्यतां हयसतां प्रयन्ति सर्वबाधाप्रशमनं त्रैलोकस्य अखिलेश्वरी एवमेव त्वयाकारा अद्मस्मद्वैरिमविनाशनम् हरि ओं श्री भगवती दुर्गा दिव्येभ्यो